अगर जीवन में प्रेम, सौंदर्य, वैवाहिक सुख और भौतिक समृद्धि की कमी है, तो शुक्र ग्रह का यह रहस्यमय मंत्र आपके जीवन को पूर्ण बना सकता है। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे स्वच्छंदने च धीमहि तन्नो शुक्रः प्रचोदयात्। ओम भृगुपुत्राय विद्महे
स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ
भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि
तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे
स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। ॐ भृगुपुत्राय विद्महे स्वच्छन्दने च धीमहि तन्नो शुक्रः प्रचोदयात्। इस दिव्य शुक्र मंत्र को शुक्रवार के दिन सफेद वस्त्र पहनकर 108 बार जपें। माता लक्ष्मी और शुक्र देव दोनों की कृपा प्राप्त होगी। अगर आप भी जीवन में प्रेम, आकर्षण और समृद्धि चाहते हैं तो वीडियो को लाइक करें, चैनल को सब्सक्राइब करें और कमेंट में लिखें ओम शुक्रदेवाय नमः।